अथ श्री रामायणे अर्ये ष सर्ग रावण का मारीच के पास जाना श्री पासमहादेव उवाच विचित निशायांस प्रभाते रथि रावणो मनसा कार्यमेक बुद्धिमान ययो मारीच सदनं परम पारमुदन्वतह मारीचस्तत्र मुनि वज्जटा वल्कल धारकः ध्यायन् हृदि समाधिबिरमे पश्य द्रावणं गृहमागतम द्रुतमुत्थाय चालिंग्य पूजयित्वा यथा विधि कृतातिथ्यं सुखासीनं मारीचो वाक्यम ब्रवीत समागमनमे तत्ते रथे नैके नरावण चिंता पर इवाभासी भासी हृदि कार्यं विचिंतयन ब्रूहि मे नहि गोप्यं चेत् करवाणि तव प्रिय न्याय चेद्ब्रूहिराजेन्द्र वृजिनम स्पृशेन्नि रावण उवाच अस्ति राजा दशरथ साकेमना ज्येष्ठः सत्यपराक्रमः विवासयामासुत वनम वन जन प्रिय भार्य सहित भ्रात्र लक्ष्मणेन समन्वित स आस्ते विपिने घोरे पंचवट्याश्रम शुभे तस्य भार्या विशालाक्षी सीता लोकविमोहिनी रामो निरपराधान्मे राक्षसान भीम विक्र खर चिने सुखमास्त्रे निर्भय भगिन्या शूर्पणाया निर्दोषायाश्चि कर्ण चिच्छेदुष्टात्मा वने्ठ निर्भय अतस्तया सहायन गाणबल्लभा आनयिष्यामि विपिने रहिते राघवेणताम् त्वम् तु मायामृगो भूत्वा ह्याश्रमादपनेष्यसि रामम् च लक्ष्मणम् चैव तदा सीताम् हराम्यहम् त्वम् तु तावत्सहायम् मे कृत्वा स्थास्यसि पूर्ववत् इत्येवम्भाषमाणम् तम् रावणम् वीक्ष्य विस्मितः केनेदमुपदिष्टम् ते मूलघातकरम् वचः स एव शत्रुर्बध्यश्च यस्त्वन्नाशम् प्रतीक्षते रामस्य पौरुषम् स्मृत्वा चित्तमद्यापि रावण बालोऽपि माम् कौशिकस्य यज्ञसंरक्षणाय सः आगतस्त्षु नैकेन पातयामाससागरे यो जनानाम् शतम् रामस्तदादिभयवीहलः स्मृत्वा स्मृत्वा तदेवाहम् रामम् पश्यामि सर्वतः दण्डकेऽपि पुनरप्यहम्बने तीक्ष्णशृङ्ग मृगरूपमेकदा मादृशैर्बहुभिरावृतोऽभ्ययाम् राघवम् जनकजासमन्वितम् लक्ष्मणेन सहितम् त्वरान्वितः आगतोऽहमथ हन्तु मुद्यतो माम् विलोक्यशरमेकमक्षिपत् तेन बिद्धहृदयोहमुद्भ्रमन् राक्षसेन्द्रपतितोऽस्मि सागरे तत्प्रभृत्यहमिदम् समाश्रितः स्थानमूर्जितमिदम् भयार्दितः राममेव सततम् विभावये भीत, भीत इव भोगराशितः राजरत्नरमणीरथादिकम् श्रोत्रयोर्यदिगतम् भयम् भवेत् राम आगत इहेति शङ्कया बाह्यकार्यमपि सर्वमत्यजम् निद्रया परिवृतो यदा स्वपे राममेव मनसानुचिन्तयन् स्वप्नदृष्टिगतराघवम् तदा बोधितो विगतनिद्रा आस्थितः तद्भवानपि विमुच्य चाग्रहम् राघवम् प्रतिगृहम् प्रयाहि भोः रक्षराक्षसकुलम् चिरागतम् तत्स्मृतौ सकलमेव नश्यते तव हितं वदतो मम भाषितम् परात्मनि राघवे त्यज विरोधमतिम् भज भक्तितः परमकारुणिको रघुनन्दनः अहमशेषमिदम् मुनिवाक्यतो शृणवमादियुगे परमेश्वरः ब्रह्मणार्थित उवाच तम् हरिः किम् तवेप्सितमहम् करवाणि तत् ब्रह्मणोक्तमरविन्दलोचन त्वम् प्रयाहि भुवि मानुषम् वपुः दशरथात्मजभावमञ्जसा जहिरिपुं दशकन्धरम् हरे अतो न मानुषो रामः साक्षान्नारायणोऽव्ययः मायामानुषवेषेण वनम् निर्भयः भूभारहरणार्थाय

सत्यसङ्कल्प ईश्वरः अतोऽहम् यत्नतः सीतामानेष्याम्येव राघवात् बधे प्राप्ते रणे वीर प्राप्स्यामि परमम् पदम् यद्वा रामम् रणे हत्वा सीताम् प्राप्स्यामि निर्भयः तदुत्तिष्ठ महाभागविचित्रमृगरूपधृक् रामं स लक्ष्मणम् शीघ्रमाश्रमादतिदूरतः आक्रम्य गच्छत्वं शीघ्रम् सुखं तिष्ठ यथा पुरा अतः परं चेद्यत्किञ्चित् भाषसे मद्विभीषणम् हनिष्याम्यसि नानेन त्वामत्रैव न संशयः मरचस्दच श्रुवा स्वात्मनेवचित यदि मघवो हनियादा मुक्त भवाणवा हनियादि चेदुस्त मे निर ध्रुविमरण रामादुत्थाय बेगत अब्रवीद रावण राजम्याजा तव प्रभो आताय गाश्रम शुद्धाबूनद प्रख्यो मृगो भूद्र रौप्यबिंदुक रनशृ मणिखुरो नीलरत्न विलोचन विद्युत्प्रभो विमुग्धास्यो विचचारबनान्तरे रामाश्रमपदस्यान्ते सीतादृष्टिपथे चरन् क्षणम् च धावत्यवतिष्ठते क्षणम् समीपमागत्य पुनर्भयावृतः एवम् समायामृगभेषरूपधृक् चचारसीताम् परिमोहयन् खलः इति श्रीमदध्यात्मरामायणे उमामहेश्वरसंवादे अरण्यकाण्डे षष्ठः सर्गः